ఓం శ్రీమాత్రే నమః. మూక పంచసతిలోని పాదారవింద శతకం. మహిమ్నః పంథానం మదన పరిపంథి ప్రణయిని ప్రభుర్నిర్నేతుం తే భవతి యతమానోపి కతమః. తథాపి శ్రీకాంచీ విహృతిరసికే కోపి మనసో విపాకస్త్వత్పాదా స్తుతివిధుషు జల్పాకయతి మాం. గలగ్రాహీ పౌరంధరా పురవనీ పల్లవరుచాం ధృతప్రాధమ్యానాం అరుణమహసామాధిమగురుః సమింధే బంధూక స్తబక సహయుధ్వా దిశి దిశి ప్రసర్పన్ కామాక్ష్యాః చరణకిరణానామరుణిమా. మరాళీనాం యానా భ్యసనకలనామూలగురవే దరిద్రాణాం త్రాణా వ్యతికరసురోద్యానతరవే తమస్కాండ ప్రౌఢి ప్రకటన తిరస్కారపటవే జనోయం కామాక్ష్యాః చరణనలినాయ స్పృహయతే. వహంతి సైందూరీం సరణిమవనం భ్రామరపురీ పురంధ్రీ సీమంతే కవికమలబాలార్కసుషమా త్రయీ సీమంతిన్యస్థనతటనిచోళ రుణపటి విభాంతి కామాక్ష్యాః పదనలినకాంతిర్విజయతే. ప్రణమ్రీభూతస్య ప్రణయకలహంత్రస్తమనసః స్మరారాతేశ్చూఢ నియతిగృహమేధీహిమకరः యయోః సాంధ్యాం కాంతిం వహతి సుషమాభిశ్చరణయోః తయోర్మే కామాక్ష్యా హృదయమపతంద్రం విహరతాం. యయోః పీఠాయంతే విబుధముకుటీనాం పటలికా యయోః సౌదాయంతే స్వయముదయభాజాభణితయః యయోర్దాసాయంతే సరసిజభవాద్యశ్చరణయోః తయోర్మే కామాక్ష్యా దినమనువరీవర్తు హృదయం. నయంతి సంకోచం సరసిజరుచం దిక్పరిసరే సృజంతి లౌహిత్యం నఖకిరణచంద్రార్ధకచితా కవీంద్రాణాం హృత్కైరవ వికసనోద్యోగజననీ స్ఫురంతి కామాక్ష్యాః చరణరుచి సంధ్యా విజయతే. వీరావైర్మాంఝైరః కిమపి కథయంతీవ మధురం పురస్తాధానమ్రే పురవిజయనిస్మేరవదనే వయస్యేవ ప్రౌఢా శిథిలయతి యా ప్రేమకలహ ప్రరోహం కామాక్ష్యాః చరణయుగళీ సా విజయతే. సుపర్వస్త్రీలోలాలకపరిచితం షట్పదకులైః స్ఫురల్లాక్షారాఘం తరుణతరణీ జ్యోతిరరుణైః భృతం కాంత్యం భోభిర్విసృమరమరంధైః సరసిజైః విధత్తే కామాక్ష్యాః చరణయుగళం బంధుపదవీం. రజః సంసర్గేऽపి స్థితమరజసామేవ హృదయే వరం రక్తత్వేన స్థితమపి విరక్తైకశరణం అలభ్యం మందానాం దదదపి సదా మందగతితాం విధత్తే కామాక్ష్యాః చరణయుగమాశ్చర్యలహరీం. జటాలామంజీరస్ఫురధరుణరత్నాం సునికరైః నిషీదంతి మధ్యే నఖరుచిజరీఘాంగపయసాం జగత్రాణం కర్తుం మమ జనని కామాక్షి నియతం
तपश्चर्यां धत्ते तव चरणपादोजयुगळी तुलाकोटिद्वन्द्वक्वणितफणिता भीतिवचसो विनम्रं कामाक्षा विसृमरमः पाटलितयोः क्षणं विन्यासेन क्षपिततमसोर्मेललितयोः पुनीयन्मूर्धानं पुरहरपुरन्द्रीचरणयोः भवानी द्रुह्येतां भवनिबिडितेभ्यो मम मुहुः तमो व्यामोहेभ्यस्तव जननि कामाक्षि चरणौ ययोर्लाक्षाबिन्दुस्फुरणधरणा धूर्जिटिजटाकुटीरा शोणाङ्कं वहति वपुरेणाङ्ककलिका पवित्रीकुर्युन्नः पदतलभुवः पाटलरुचः परागास्ते पाप प्रशमनधुरीणः परशिवे कणं लब्धुं येषां निजशिरसि कामाक्षि विवसा वलन्तो ह्यातन्वन्त्यः महमिकां माधवमुखाः बलाकामालाभिर्नकरुचिमयीभिः परिवृते विनम्रस्वर्णारि विकचकचकालाम्बुदकुले स्फुरन्तः कामाक्षि स्फुटदलितबन्धूकसुहृदः तटिल्लेखायन्ते तव चरणपादोजकिरणाः सरागसद्वेषः प्रसृमरसरोजे प्रतिदिनं निसर्गादाक्रामन् विभुतजनमूर्धानमधिकं कथंकारं मातः कथय पदपद्मस्तव सतां नतानां कामाक्षि प्रकटयति कैवल्यसरणिम् जपालक्ष्मी शोणो जनितपरमज्ञानलहरी विकासव्यासङ्गो विफलितजगज्जाड्यगरिमा मनःपूर्वाध्रिं मे तिलकयतु कामाक्षि तरसा तमस्काण्डद्रोही तव चरणपादोजरमणः नमस्कुर्मः प्रेङ्खन्मणिकटकनीलोत्पलमहः पयोधौरिङ्खद्भिर्नखकिरणफेनैर्धवलिते स्फुटं कुर्वाणाय प्रबलजलधौर्वाणलसिका वितर्कं कामाक्ष्याः सततमरुणिम्ने चरणयोः शिवे पाशायेताम् अलघुनितमः कूपकुहरे दिनाधीसायेतां मम हृदयपादोजविपिने नभो मासायेतां सरसकवितारीति सरिति त्वदीयौ कामाक्षि प्रसृतकिरणौ देवि चरणौ निशक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः समैर्जुष्टं शुद्धैरधरमिव रम्यैर्द्विजगणैः शिवे वक्षो जन्मद्वितीयमिव मुक्तश्रितमुमे त्वदीयं कामाक्षि प्रणतशरणं नौमि चरणं नमस्य संसज्जन्नमुचि परिपन्थि प्रणयिनी निसर्गप्रेङ्कोळत्कुरलकुलकालाहिषबले न कच्छाया दुग्धो दधिपैसिते वैद्रुमरुचां प्रचारं कामाक्षि प्रचुरयति पादाब्जसुषमा कदा दूरीकर्तुं कटुधुरितकाकोलजनितं
महन्तं सन्तापं मदनपरिपन्थि प्रियतमे क्षणात्ते कामाक्षि त्रिभुवनपरितापहरणे पटीयां संलप्स्ये पदकमलसेवामृतरसं ययोः सान्ध्यां रोचिः सततमरुनिम्ने स्पृहयते ययोश्चान्द्रीकान्तिः परिपतति दृष्ट्वा नखरुचिं ययोः पाकोद्रेकं पिपटिषति भक्त्या किसलयं मृदिम्नः कामाक्ष्या मनसि चरणौ तौ तनुमहे जगन्नेदं नेदं परमिति परित्यज्य यतिभिः कुशाग्रीयस्वान्तैः कुशलधिषणैः सहस्रशरणौ गवेष्यां कामाक्षि ध्रुवमकृतकानां गिरिसुते गिरामैदं पर्यं तव चरण माहात्म्यगरिमा कृतस्नानं सहस्रामृतसरसि कामाक्षि नितरां दधानं वैसद्यं कलितरसमानन्दसुधया अलङ्कारं भूमिर्मुनिजनमनश्चिन्मयमः पयोधैरन्तस्थं तव चरणरत्नं मृगयते मनोगेहे मोहोद्भवतिमिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विधत्तां कामाक्षि प्रसृमरतमोः वञ्चनजनः क्षणार्धं सान्निध्यं चरणमणिदीपो जननि ते कवीनां चेतोवन्नकररुचिसम्पर्कि विबुधा स्रवन्ति स्रोतोवत् पटुमुखरितं हंसकरवैः दिनारम्भश्रीवन्नियतमरुणच्छायसुभगं मदन्तः कामाक्ष्या स्फुरतु पदपङ्केरुहयुगम् सदा किं सम्पर्कात् प्रकृतिकठिनैर्नाकिमुकुटैः तटैर्निहाराद्रे अधिकमनुना योगी मनसा विभिन्ते सम्मोहं शिशिरयति भक्तानपि दृशाम् अदृश्यं कामाक्षि प्रकटयति ते पादयुगळम् पवित्राभ्यामम्बा प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षि प्रसभमभिभूतैः सचकितैः प्रवालैरम्भोजैरपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरितनानाद्विजगणैः चिरादृश्या हंसैः कथमपि सदा हंससुलभं निरस्यन्ति जाड्यं नियतजडमत्यैकशरणम् आदोषव्यासङ्घात् सततमपि दोषप्तिमलिनं पयोजं कामाक्ष्याः परिहसति पादाब्जयुगळी सुराणामानन्दप्रबलनतया मण्डनतया न केन्दुज्योत्स्नाभिर्विसृमरतमः खण्डनतया पयोजश्रीद्वेषाव्रतरततया त्वच्चरणयोः विलासः कामाक्षि प्रकटयति नैसाकरदशाम् सितिम्ना कान्तीनां नखरजनुषां पादनलिनच्च वीणां सोनिम्ना तव जननि कामाक्षि नमने लभन्ते मन्दाराघ्रदितनव बन्धूककुसुमस्रजां सामीचीन्यं सुरपुरपुरन्ध्रीकचभराः स्फुरन्मध्ये शुद्धे नखकिरणदुग्धाब्धिपयसां वहन्नब्जुं चक्रं दरमपि च रेखात्मकतया श्रितो मात्स्यं रूपं श्रियमपि दधानो निरुपमां त्रिधामा कामाक्ष्याः पदनलिननामा विजयते नखश्रीसन्नद्धस्तबकनिचितस्वेच्छकिरणैः पिसङ्गैः कामाक्षि प्रकटितसत्
पल्लवरुचिः सतां गम्यस्यङ्खे सकलफलदाता सुरतरुः त्वदीयः पादोऽयं तुहिनगिरिराजन्यतनये वषट्कुर्वान्माञ्झेरककळकळैः कर्मलहरी हवींषिः प्रोदण्डं ज्वलति परमज्ञानदहने महीयान् कामाक्षि स्फुटमहिषिजो होति सुधियां मनोवेद्यां मातस्तव चरणयुज्व विजयते महामन्त्रं किञ्चिन्मणिकटकनाथै मृदु जपन् क्षिपन् दिक्षु स्वच्छं नखरुचिमयं भास्मनरजः नतानां कामाक्षी प्रकृतिपटुरुच्चाट्य ममता पिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम् उदीते बोधेन्दौ तमसि नितरां जग्मुषि दशां दरिद्रां कामाक्षी प्रकटमनुरागं विदधति स्थितेनाच्छाद्याङ्गं नखरुचिपटेनाङ्घ्रियुगळी पुरन्द्रे ते मातः स्वयमभिसरत्यैव हृदयम् दीनारम्भः सम्पन्नलिनविपिनानामभिनवो विकासो वासन्तः सुखविपिकलोकस्य नियतं प्रदोषः कामाक्षि प्रकटपरमज्ञानशिशिनः चकास्ति त्वत्पाद स्मरणमहिमा शैलतनये धृतच्छायं नित्यं सरसिरुहमैत्रीपरिचितं निधानं दीप्तीनां निखिलजगताबोधजनकं मुमुक्षूणां मार्गप्रधनपटुकामाक्षि पदवीं पदं ते पातङ्गीं परिकलयते पर्वतसुते सेने स्त्रीत्वा मोहाम्बुधि मदनसमरूढो मनसः क्रमात् कैवल्याख्यां सुकृतिसुलभां सौधवलभीं लभन्ते निःश्रेणिमिव झटिति कामाक्षि चरणं पुरश्चर्याभिस्ते परमधनसीमन्तिनि जनाः प्रचण्डार्तिक्षोभा प्रथमसुहृदे प्रातिभसरित् प्रवाहप्रोदण्डी करणजलदाय प्रणमतां प्रदीपाय प्रौढे भवतमसि कामाक्षि चरणा प्रसादोन्मुख्याय स्पृहयति जनोऽयं जननि ते मरुब्धिः संसेव्या सततमपि चाञ्चल्यरहिता साधारुण्यं यान्ति परिणतिदरिद्राणसुषमां गुणोत्कर्षान्माञ्झीरजकलकलैस्तर्जन पटुः प्रवालं कामाक्ष्याः परिहसति पादाब्जयुगळी जगद्रक्षा दक्षानलिनरुचिशिक्षा पटुतरा समैर्नम्या रम्या सततमभिगम्य बुधजनैः द्वयी लीलालोल श्रुतिषु सुरपालाधिमुकुटितटी सीमाधामा तव जननि कामाक्षि पदयोः गिरां धूरौ चोरौ जडिमतिमिराणां कृतजगत् परित्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ नखैस्मेरौ सारौ निगमवचसां खण्डितभवा ग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये अविश्रान्तं पङ्खं यदपि कलयन्यावकमयं
निरस्यन् कामाक्षि प्रणमनजुषां पङ्कमखिलं तुलाकोटिद्वन्द्वं दददपि च गच्छन्न तुलताम् गिरां मार्गं पादो गिरिवरसुते लङ्घयति ते प्रवालं सव्रीलं विपिनभिवरे वेपयति या स्फुरल्लीलं बाला तपमधिकबालं वदति या रुचिं सान्ध्यां वन्ध्यां विरचयति या वर्धयतु सा शिवं मे कामाक्ष्याः पदनलिनपाटल्यलहरी किरणज्योत्स्नारीतिं नखमुखरुचाहं समनसां वितन्वानः प्रीतिं विकचत्तरुणाम्भोरुहरुचिः प्रकाशश्रीपादस्तव जननि कामाक्षि तनुते शरत्कालप्रौढिं शशिशकलचोढप्रियतमे नखां कोरस्मेरद्युतिविमलगङ्गाम्भसि सुखं कृतस्नानं ज्ञानामृतममलमास्वाद्य नियतम् उदञ्चन्माञ्झीरस्फुरणमणिदीपे मम मनोज्ञे कामाक्ष्याः चरणमणिहार्म्ये विहरताम् भवाम्भोधौ नौकां जडिमविपिने पावकशिखाम् अमर्तेन्द्रादीनामधिमुकुटमुत्तं सकलिकां जगत्तापे जोष्णामकृतकवच भञ्जरपुटे सुखश्रीं कामाक्ष्या मनसि कलये पादयुगळीम् परात्मा प्राकाश्या प्रतिफलनचुञ्चुः प्रणमतां मनोज्ञस्त्वत्पादो मणिमुकुरमुद्रां कलयते यदीयां कामाक्षी प्रकृतमसृणः सोधकदशां विधातुं चेष्टन्ते वलरिपुवधूटिकचभराः अविश्रान्तं तिष्ठन्न कृतकवचः कन्दरपुटी कुटीरान्तः प्रौढं नखरुचिसटालिं प्रकटयन् प्रचण्डं खण्डत्वं नयतु मम कामाक्षि तरसा तमोवेतण्डेन्द्रं तव चरणकण्ठीरवपतिः पुरस्तात् कामाक्षि प्रचुररसमाकण्डलपुरी पुरन्ध्रीणां लास्यं तव ललितमालोक्य शनकैः नखश्रीभिः स्मेर बहुवितनुते नूपुररवैः चमत्कृत्याशङ्के चरणयुगली चाटुरचनाः सरोजं निन्दन्ति नखकिरणकर्पूरशिशिर निषिक्ता मारारेः मुकुटशिशिरेका हिमजलैः स्फुरन्ति कामाक्षि स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्रीं पथिकसदृशा पादयुगली नतानां सम्पत्तेः अनवरतमाकर्षणजपः प्रेरोहात् संसार प्रसरगरिमास्तम्भनजपः त्वदीयः कामाक्षि स्मरहरमनोमोहनजपः पटीयान्नः पायात् पदनलिनमञ्जीरनिनदः विधन्विधानाथे मम शिरसि कामाक्षि कृपया पदाम्बोजन्यासं पशुपरिबृढप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पापरिसरं दृशानानद्यन्ते नलिनभवनारायणमुखाः
प्रणमोऽध्यात्बृन्दारक मुकुटमन्दारकलिका विलोलल्लोलम्भ प्रकरमयधूमप्रचुरिमा प्रदीप्तः पादाब्जद्युतिवितति पाटल्यलहरी कृशानुः कामाक्ष्या मम दहतु संसारविपिनम् वलक्षश्रीरुक्षाधिप शिशुसदृक्षा तव नखैः जिगृक्षुर्दक्षत्वं सरसिरुहभिक्षुत्वकरणे क्षणान्मे कामाक्षि क्षपितभवसंक्षोभगरिमा वचो वैचक्षण्यं चरणयुगलीपक्ष्मलयतात् समन्तात् कामाक्षी क्षततिमिरसन्तानसुभगान् अनन्ताभिर्भाभिर्दिनमनुदिगन्तान् विरचयन् अहन्तायाहन्त मम जडिमदन्तावलरिपुः विभिन्तां सन्तापं तव चरणचिन्तामणिरसौ दधानो भास्वत्थाम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्य गुरुरपि कवित्वं च कलयन् गतो मन्धो गङ्गाधरमहिषि कामाक्षि भजतां तमः केतुर्मातस्तव चरणपद्मो विजयते नयन्ती दासत्वं नलिनभवमुख्यन्न सुलभा प्रधानाद्धीनानाम् अमरतरुदौर्भाग्यजननीं जगज्जन्मक्षेम क्षयविधिषु कामाक्षि पदयोः धुरीणामीष्टे कस्तव भणितुमाहो पुरुषिकाम् जनोऽयं सन्तप्तो जननि भवचण्डांशुकिरणैः आलब्ध्वैकं शीतं कणमपि परज्ञानपयसः तमो मार्गे पान्दस्तव झटिति कामाक्षि शिशिरां पदाम्भोजच्छायां परमशिवजाये मृगयते जयत्यम्बः श्रीमन्नखकिरणचीनां सुखमयं वितानं बिभ्राणे सुरमुकुटसङ्घट्टमशृणे निजारुण्यक्षोमास्तरणवति कामाक्षि सुलभा बुधैः संविन्नारि तव चरणमाणिक्यभवने प्रतिमः कामाक्षि स्फुरिततरुणादित्यकिरणा श्रियो मूलद्रव्यं तव चरणमद्रीन्द्रतनये सुरेन्द्रासामापूरयति यदसौ ध्वान्तमखिलं धुनीते दिग्भागान् अपि च महसा पाटलयते महाभाष्याव्याख्या पटुशयनमारोपयति वा स्मराव्यापारेष्य पिशुननिटलं कारयति वा द्विरेफाणामध्यासयति सततं वाधिवसतिं प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्यगरिमा विवेकाम्बस्तोत्रस्नपनपरिपाटि शिशिरिते समीभूते शास्त्रस्मरणहल सङ्कर्षणवसात् सतां चेतक्षेत्रे वपति तव कामाक्षि चरणो महासंवित्सस्य प्रकरवरबीजं गिरिसुते दधानो मन्दारस्तबकपरिपाटीं नखरुचा वहन् दीप्तासोणाङ्गुलिपटलचाम्पेयकलिकाः अशोकोल्लासं नः प्रचुरयतु कामाक्षि चरणो विकासी वासन्तः समय इव ते सर्वदयिते न कांशु
प्राचुर्यप्रसृमरमराळाभिधवलः स्फुरन्माञ्झीरोद्यन् मरकतमहाशैवलयुतः भवत्यः कामाक्षि स्फुटचरणपाटल्यकपटो न दशो नाभिज्ञो नगपतितनूजे विजयते धूनानां पङ्कौघं परमसुलभं कण्टककुलैः विकासव्यासङ्गं विदधति पराधीनमनिशं नखेन्दुज्योत्स्नाभिर्विशदरुचिकामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम् करीन्द्रायाद्रुह्यात् अलसगतिलीलानुविमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्भोजद्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां सान्तानां कथमनिशमस्मै स्पृहयते निरस्ताशोणिम्ना चरणकिरणानां तव शिवे समिन्धाना सन्ध्य रुचिरचलराजन्यतनये असामर्थ्यादेनं परिभवितुमेतत्समरुचां सरोजानां जाने मुकुळयति शोभं प्रतिदिनम् उपादिक्षदाक्ष्यं तव चरणनामा गुरुरसौ मराळानां शङ्के मसृणगतिलालित्य शरणौ अतस्ते निस्तन्ध्रं नियतममुना सख्यपदवीं प्रसन्नं पादोजं प्रतिदधति कामाक्षि कुतुकं दधानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैः द्विजादीशश्लाघा विधिषु विदधद्भिर्मुकुलतां रजोमिश्रैर्पद्मैर्नियतमपि कामाक्षि पदयोः विरोधस्ते युक्तो विषमसरवैरिप्रियतमे कवित्वश्रीमिश्री करणनिपुणौ रक्षणचनौ विपन्नानां श्रीमन्नलिनमशृणौ शोणकिरणौ मुनीन्द्राणामन्तःकरणशरणौ मन्दशरणौ मनोज्ञौ कामाक्ष्या धुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मादपि च परयोर्मुक्तिकरयोः नखश्रीभिर्जोष्णा कलिततुलयोस्ताम्रतलयोः निलीये कामाक्ष्या निगमनुतयोर्नाकिनतयोः निरस्तन् प्रोन्मीलन् नलिनमदयोरेव पदयोः स्वभावाद्यन्योन्यं किसलयमपीदं तव पदं प्रदिम्ना सोनिम्ना भगवति दधाते सदृशतां वने पूर्वस्वेच्छा सततमवने किन्तु जगतां परस्येथं भेदः स्फुरति हृदि कामाक्षि सुधियाम् कथं वाचालोऽपि प्रकटमणिमञ्जीरनिनदैः सदैवानन्दाद्रान् विरचयति वाचं यमजनान् प्रकृत्या ते शोणच्छविरपि च कामाक्षि चरणो मनीषा नैर्मल्यं कथमिव नृणां मां सलयते चलतृष्णावीची परिचलनपर्याकुलतया मुहुर्भ्रान्त्या तान्तः परमशिव वामाक्षि परवान् तितिर्षुः कामाक्षि प्रचुरतरकर्माम्बुधिममुं कदाहं लप्स्येते चरणमनिसेतुं गिरिसुते
विशुष्यान्तं प्रज्ञा सरिति दुरिता ग्रीष्मसमया प्रभावेण क्षीणे सति मम मनः केकिनिषुचा त्वदीयः कामाक्षि स्फुरितचरणाम्बोधमहिमा नभो मासाटोपं नगपतिसुते किं न कुरुते विनम्राणां चेतो भवनवलभिः सीम्नि चरणा प्रदीपे प्राकाश्यं ददति तव निर्धूततमसि असीमा कामाक्षि स्वयमलघु दुष्कर्मलहरी विघूर्णन्ति शान्तिं सुलभपरिपाटीव भजते विराजन्ते शुक्तिर्नखकिरणमुक्ता मणिततेः विभत्पाधो रासौ तररपि नराणां प्रणमतां त्वदीयः कामाक्षि ध्रुवमलघुवह्निर्भववने मुनीनां ज्ञानाग्ने ररणिरयमं घ्रिर्विजयते नमस्थै संसेव्यः सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वश्री सुललितविपञ्चीकलरवैः भवत्या चिन्धानो भवगिरिकुलं जृम्भिततमो बलद्रोहे मातश्चरणपुरुहोतो विजयते वसन्तं भक्तानामपि मनसि नित्यं परिलसत् घनच्छायापूर्णं शुचिमपि नृणां तापशमनं नखेन्दुज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमामः कामाक्ष्याः चरणमधिकाश्चर्यकरणम् कवीन्द्राणां नानाभणितिगुणचित्रीकृतवचः प्रपञ्चव्यापार प्रकटनकलाकौशलनिधिः अधः कुर्वन्नब्जं सनकभृगुमुख्यैर्मुनिजनैः नमस्यः कामाक्ष्याः चरणपरमेष्टि विजयते भवत्यः कामाक्षि स्फुरितपदपङ्केरुहभुवां परागाणां पूरैः परिहृतकळङ्कव्यतिकरैः नतानामामृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते तव त्रस्तं पादात् किसलयमरण्यान्तरमघात् परं रेखारूपं कमलममुमेव श्रितमभूत् जितानां कामाक्षि द्वितीयमपि युक्तं परिभवे विदेशे वासो वा चरणगमनं वा निजरिपोः गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा कटाक्षार्कज्योतिः शमितममता बन्धतमसः यतन्ते कामाक्षि प्रतिदिवसमन्तर्दृढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः जडानामप्यम्भस्मरणसमये त्वच्चरणयोः भ्रमन्मन्दक्ष्माभृद्घुमघुमित सिन्धुप्रतिभटाः प्रसन्नः कामाक्षि प्रसभमधरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवादः
कर्तुं किमिव यतते केळिगमने भवस्येवानन्दं विदधपि कामाक्षि चरणो भवत्यस्तद्रोहं भगवति किमेवं वितनुते यदत्यन्तं तां यत् अलसगतिवार्ता स्वपि शिवे तदेतत् कामाक्षि प्रकृतिमृदुलन्ते पदयुगं किरीटैः सङ्घट्टं खदमिव सुरोगस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते मनोरङ्गे मत्के विबुधजनसम्मोदजननी परागव्यासङ्गा सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षि प्रकटयतु लास्यप्रकरणं रणन्माञ्जीराते चरणयुगलीनर्तनवधूः परिष्कुर्वन्मातः पशुपतिकपर्धं चरणराट् पराचां हृत्पद्मं परमभणितीनां च मकुटं परस्ते पादोऽयं परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुषितपादोजमहिमा प्रसूनैः सम्पर्कात् अमरतरुणी कुन्तलभवैः अभीष्टानां दानात् अनिशमपि कामाक्षि नमतां स्वसङ्घात् कङ्केळि प्रसवजनकत्वेन च शिवे त्रिधा दत्ते वार्तं सुरभिरिति पादो गिरिसुते महामोहस्तेन व्यतिकरभयात् पालयति यो विनिक्षिप्तं स्वस्मिन् मुनिजनमनोरत्नमनिशं सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते सदा स्वाधुङ्कारं विषयलहरीशालिकणिकां समास्वाद्य श्रान्तं हृदयशुकपोतिं जननि मे कृपाजाले पाले क्षणमहिषि कामाक्षि रभसा गृहीत्वा रुन्धिताः तव पदयुगळी पञ्जरपुटे धुनानां कामाक्षि स्मरणलवमात्रेण जडिमा ज्वरप्रौढिं गूढस्थितिनिगम नैकुञ्जकुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः चिराद् अन्विष्यन्तः तव चरणसिद्धौषध इदम् रणन्मञ्जेराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मथिततिमिराभ्यां नखरुच निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते सरागे राकेन्दुप्रीतिनिधिमुखे पर्वतसुते चिरालभ्ये भक्त्या शमधनजनानां परिषदां मनोभृङ्गो मत्कः पदकमलयुग्मे जननि ते प्रकामं कामाक्षि त्रिपुरहरवामाक्षि रमतां शिवे संविद्रूपैः शशिशकलचूडप्रियतमे सेनैर्गत्यागत्याजितसुरवरेभे गिरिसुते यतन्ते सन्तस्ते चरणनलिनालानयुगळे सदा बद्धुं चित्तप्रमदनकरि यूथं दृढतरम्
यशस्सोऽथे माथर्मधुरकवितां पक्ष्मलयते श्रियं धत्ते चित्ते कमपि परिपाकं प्रधयते सतां पाशग्रन्थिं शिथिलयति किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणतिपरिपाटी चरणयोः मनीषां माहेन्द्रीं ककुभमिव ते कामपि दशां प्रधत्ते कामाक्ष्याः चरणतरुणाधीत्यकिरणः यदीये सम्पर्के धृतरसमरन्द कवयतां परिपाकं धत्ते परिमलवती सूक्तिनलिनी पुरामाराराते पुरमजयधम्बस्तव शतैः प्रसन्नायां सत्यां त्वयि तु हि न शैलेन्द्रतनये अतस्ते कामाक्षि स्फुरतु तरसा कालसमये समायाते मातर्मम मनसि पादाब्जयुगळम् पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतकरहितानां परिभृढे जनानामानन्दं जननि जडयन्तं प्रणमतां त्वदीयं कामाक्षि प्रतिदिनमहं नौमि विमलम् इदं यः कामाक्ष्याः चरणनलिनस्तोत्रशतकं जपन्नित्यं भक्त्या निखिलजगदाह्लादजनकं स विश्वेषां वन्द्यः सकलकविलोकैकतिलकः चिरं भुक्त्वा भोगान् परिणमति चित्रूपकलया. ఓం శ్రీ కామాక్షిదేవే నమో నమః. మోక పంచశతులని పాదారవింద శతకం 1 నుంచి 103 శ్లోకాలు. జై కామాక్షి.